श्री धरान्तवृतदीर्घाक्षी तरहासोज्ज्वलमुखी गुरुमूर्तिर्गुणनिधिर्गोनाथा कार्यालापविनोदिनी सचामरमामानि सव्यदक्षिणसेविता आदिशक्तिप्रदेयात्मा परमा परमाकृतिः अनेककोटिब्रह्माण्डजननी कैवल्यप्रदायिनी त्रिपुरात्मजगत्पञ्चा त्रिमूर्तिस्तदशेष्टिः यक्षदेवीगन्धाभ्यासिद्धकाञ्चिताः गौरी गन्धर्वसेविता विश्वगर्भा सतगर्भा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधाराप्रतिष्ठा सर्वसर्वप्रधानिनी अष्टमूर्तिविनामिनी लोकयात्राधारिणी एकाकिनी भूभूतानित्यवर्जिता अन्नदावसदार्था ब्रह्मात्मैक्यस्वरूपिणी ब्रह्मप्राप्ति ब्राह्मी ब्रह्मानन्दाभिप्रिया भाषारूपा मृतसेना भावा भावना सम्मोहिनी सरस्वती शास्त्री महामारूपिणी सर्वबाधिर्मुक्ता सदाशिवमुक्तिप्रदाः साध्य गुरुमण्डलरूपिणी लोकेर्नामकाराध्या मायां दुःखी गणां भागुखीकाराध्या कोमलाङ्गी गुरुप्रिया सुभद्रा सर्वतत्रेषु दक्षिणामूर्तिरूपिणी कनकादिसमाराध्या शिवज्ञानप्रदायिनी शुक्लान्तकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीतात्मविद्याङ्गेश्वरी नित्याङ्गलधिष्ठाना मुक्तिदा मुक्तिरूपिणी दास्यप्रिया भागवता भवदावसदावष्टिः पापान्यनारदा दौर्भाग्यतोलमातुलाद्राध्वान्तरप्रभा भाग्याभिजनिका भक्तचक्रकेकिघनाघना घोरभक्तिदानिका महेश्वरी महाकाले महाग्रासा महाशना अपर्णाचण्डिका चण्डमुण्डा सुकृष्णोदरी क्षणाक्षरात्मिका सर्वलोकेशे विश्वधारिणी देवविधात्री भगात्मिका कृपा पुष्पविभागिः ओजोवतीर्तिधरा इत्यरूपा प्रियकृता गुराराध्यामिराधर्षा विष्णुमुखी प्रत्यग्रूपा महाकाशा प्राणदा प्राणरूपिणी निर्वाणाध्यात्मिकस्तराज्योधुः त्रिपुरेशे जयत्सेना निस्ते गुण्यापरापरा सत्यज्ञानानन्दरूपा सामरस्यपरायणा कपर्दनी कलामाला कामधः कामरूपिणी गणानिधे कान्तगणानसज्ञानसशयबुद्धिः पुष्टापरातरा पूज्या पुष्करा पुष्कराक्षणा परज्योतिः परन्धाम परमाणुः परात्परा आशः विसर्त्रे प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः ज्ञानेश्वरी प्राणदात्रे विद्याशक्तिरूपिणी विशृङ्खला विभक्तस्था वीरमातादेव प्रसूः मुक्तिनिलयामूलविग्रहरूपिणी भावज्ञा भवलोकघ्री भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मुक्तसारत्नोदरी उदारकीर्तिवृत्ता कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रह कार्यकारणनिर्मुक्ता कामकैतरङ्गिता अनन्तकनकतापङ्कालयनारिप्रधारिणी अजाक्षय निर्मुक्ता मुक्ताक्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बृहमुखसुदुर्मुखा निष्ठा त्रिपुरमार्वी निरामया निरालम्बा स्वात्मा रामा सुधा सतिः संसारमार्गनिर्मग्न समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराष्टाक्रमाक्तिवाङ्गला दक्षिणादक्षिणाराध्या तस्मै केवलानन्त्य केवलप्रदायिनी स्तोत्रप्रिया स्तुतिमती संस्कृतवैभवा मनस्वती महावती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदाम्नो मयि योगकेशवी मानस्था उज्ज्वली वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतविचारिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्याप्रदायिनी ज्ञानज्ञेयस्वरूपिणी योनमुद्राखण्डेशे त्रिगुणाम्बात्मनुजा निघाभृताज्ञावाञ्छदार्थप्रदायिनी अभ्यासांशयज्ञातायणखारूपिणी अव्याधिकरणामूर्तिज्ञानधातदीपिका आपानलोकनिवासुन्दरी श्रीजिज्ञानाजनया श्रीमत्त्रिपुरसुन्दरी श्रीशिवानुशक्तिरूपिणी ललिताम्बिका एवं श्रीरङ्गनादेव्या नाम्नां साहस्रगञ्जगुः। ॐ श्रीमात्रे नमः। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिरकीकण्ठसम्भूता देवकार्यसमुज्जिता विद्युद्भानुसहस्राभासमन्विता रागस्वरूपभाषाढ्या क्रोधाकाराङ्कुशोर्जुना मनोरूपेक्षदोदण्डा भक्तिकर्माप्रसादिका विजानप्रभाकामेशमानसप्रभाकमण्डला कारव्यरसनादाम्भूषिता कामेशज्ञातसौभाग्यमार्गोरुद्रयान्विता माणिक्यमुक्ताकारजनद्विराजिता त्रिगोपरक्षकस्फुरदुणभिलिखिता गुणगल्भाकर्मपुष्टनेष्टप्रबलान्विता निगदिति सच्चनिधमजनद्रोग्ना पदद्वयप्रभाकारपराकृतसुरविता श्रीज्ञानवञ्चैरवञ्चश्रीपदाम्बुजा श्रीमन्नगरणाधिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासंस्थिता महापद्माटवी संस्था। जय गुरुदत्त। అవధూత దత్తపీఠాధిపతి శ్రీ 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 గణపతి సచ్చిదానంద స్వామిజీ వారి దివ్య ఆశీస్సులతో అవధూత దత్తపీఠ ఉత్తరాధికారి శ్రీ దత్త విజయాంతీర్థ స్వామిజీ వారి దివ్య సంకల్పంతో దత్తాశ్రమంలో తలపెట్టిన చండీయాగ సహిత కోటి కుంకుమార్చన అత్యద్భుతంగా జరుగుతోంది. ఈరోజు 10వ రోజు మరి మహిళలు భక్తులు పెద్ద ఎత్తున పాల్గొని కుంకుమ పూజ చేస్తున్నారు. ఈ యొక్క కార్యక్రమం రేపటితో ముగుస్తుంది. మరి కోటి సంఖ్య 11 రోజులు ఈసారి అమ్మవారి శరన్నవరాత్రి 11 రోజులు వచ్చాయి, మనందరికీ తెలిసిన విషయమే. కోటి సంఖ్య మరి ఎప్పుడు అనుకుంటే అమ్మవారి సంకల్పంతో అమ్మవారి దయ వలన మనకి 6వ రోజే కోటి సంఖ్య పూర్తవడం జరిగింది. అయినప్పటికీ కూడా శ్రీ స్వామిజీ వారి ఆదేశాల ప్రకారము నవరాత్రులు 10 రోజులు అంటే 11 రోజులు కూడా కోటి కుంకుమార్చన జరగాలని చెప్పి నిర్ణయించారు. కాబట్టి కార్యక్రమం కొనసాగిస్తున్నాము. భక్తులు చాలా పెద్ద సంఖ్యలో పాల్గొంటున్నారు. అలాగే ఇవాళ చండీ హోమం అయిపోయింది. ఇంకా రేపు ఉదయం కార్యక్రమం ఏంటంటే రేపు ఉదయం చండీ హోమం మహాపూర్ణాహుతి, అలాగే కోటి కుంకుమార్చన తుది దశ. అలాగే మన భక్తులందరూ కోరిక మేరకు రేపు మన సెమీ పూజ కూడా రేపు మధ్యాహ్నం 12 గంటలకే సెమీ పూజ కూడా పెట్టడం జరిగింది. కాబట్టి భక్తులందరూ ఈ అవకాశాన్ని వినియోగించుకుని పెద్ద ఎత్తులో పాల్గొని మనందరికీ తెలుసు సెమీ పూజ చేస్తే మన పాపాలు ప్రక్షాళన అవుతాయని చెప్పని. కాబట్టి ఈ కార్యక్రమంలో తప్పకుండా అందరూ పాల్గొని ఈ కార్యక్రమం జయప్రదం చేస్తామని కోరుకుంటున్నాం. భగవంతుడు ఆశీస్సులు, అమ్మవారి ఆశీస్సులు భక్తులందరికీ కూడా సంపూర్ణంగా ఉండాలని కోరుకుంటూ జై గురుదత్త.